नमो नमः। सादरं वन्दनानि। वयं प्रतिवर्षं संस्कृतसप्ताहम् आचरामः। संस्कृतसप्ताहस्य प्रथमदिने श्रावणशुद्धत्रयोदश्यां 25 ऑगस्ट दिनाङ्के 10 सुभाषितानि समूहरूपेण वयं गायामः। एतदर्थम् एतानि सुभाषितानि ध्वनिरूपेण सज्जीकृतानि सन्ति। कण्ठस्थीकरणार्थम् एतस्य उपयोगं कृत्वा वयं विद्यालयेषु, महाविद्यालयेषु, संस्कृतपठनकेन्द्रेषु च महता प्रमाणेन सुभाषितानि गायामः। उत्साहो बलवानार्य, उत्साहो बलवानार्य, उत्साहो बलवानार्य, उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, नास्त्युत्साहात् परं बलम्, नास्त्युत्साहात् परं बलम्, नास्त्युत्साहात् परं बलम्, सोत्साहस्यास्ति लोकेऽस्मिन्, सोत्साहस्यास्ति लोकेऽस्मिन्, सोत्साहस्यास्ति लोकेऽस्मिन्, सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, न किञ्चिदपि दुर्लभम्, न किञ्चिदपि दुर्लभम्, न किञ्चिदपि दुर्लभम्, उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, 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 सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, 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 उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, उत्साहो बलवानार्य, नास्त्युत्साहात् परं बलम्, सोत्साहस्यास्ति लोकेऽस्मिन्, न किञ्चिदपि दुर्लभम्, निर्वनो वध्यते व्याघ्रो, निर्व्याघ्रं छिद्यते वनम्, तस्मात् व्याघ्रो वनं रक्षेत्, वनं व्याघ्रं च पालयेत्, निर्वनो वध्यते व्याघ्रो, निर्व्याघ्रं छिद्यते वनं, तस्मात् व्याघ्रो वनं रक्षेत्, वनं व्याघ्रं च पालयेत्, क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्, क्षणे नष्टे कुतो विद्या, कणे नष्टे कुतो धनम्, क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्, क्षणे नष्टे कुतो विद्या, कणे नष्टे कुतो धनम्, अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौषधम्, अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः, अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौषधम्, अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः, दशपुत्रसमा कन्या
दशपुत्रान् प्रवर्धयन् यत्फलं लभते मर्त्यस्तल्लभ्यं कन्ययैकया दशपुत्रसमा कन्या दशपुत्रान् प्रवर्धयन् यत्फलं लभते मर्त्यस्तल्लभ्यं कन्ययैकया एकमप्यक्षरं यस्तु गुरुः शिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्त्वा सो नृणी भवेत् एकमप्यक्षरं यस्तु गुरुशिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्त्वा सो नृणी भवेत् पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते स्वभावं न जहात्येव साधुरापद्गतोऽपि सन् कर्पूरः पावकस्पृष्टः सौरभं लभतेतराम् स्वभावं न जहात्येव साधुरापद्गतोऽपि सन् कर्पूरः पावकस्पृष्टः सौरभं लभतेतराम् आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः परं परोपकारार्थं यो जीवति स जीवति आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः परं परोपकारार्थं यो जीवति स जीवति अमृतं संस्कृतं मित्र सरसं सरलं वचः एकतामूलकं राष्ट्रे ज्ञानविज्ञानपोषकम् अमृतं संस्कृतं मित्र सरसं सरलं वचः एकतामूलकं राष्ट्रे ज्ञानविज्ञानपोषकम्